अथ 27 सर्गः। अथ ताम्रजनीमुष्य विश्वामित्रो महायशाः प्रहस्य राघवम् वाक्यमुवाच मधुरस्वरम्। परितुष्टोऽस्मि भद्रन्ते राजपुत्रमहायशः, प्रीत्या परमया युक्तो ददाम्यस्त्राणि सर्वशः। देवासुरगणान् वापि सगन्धर्वोरगान् भुवि, यैरमित्रान् प्रसह्याजौ वशीकृत्य जयिष्यसि। तानि दिव्यानि भद्रन्ते ददाम्यस्त्राणि सर्वशः। दण्डचक्रम् महद्दिव्यम् तव दास्यामि राघव, धर्मचक्रम् ततो वीरकालचक्रम् तथैव च। विष्णुचक्रम् तथात्युग्रमैन्द्रम् चक्रम् तथैव च। वज्रमस्त्रम् नरश्रेष्ठ शैवम् शूलवरम् तथा। अस्त्रम् ब्रह्मशिरश्चैव ऐशीकमपि राघव, ददामि ते महाबाहो ब्राह्ममस्त्रमनुत्तमम्। गदे द्वे चैव काकुत्स्थमोदकी शिखरी शुभे, प्रदीप्ते नरशार्दूल प्रयच्छामि नृपात्मजा। धर्मपाशमहम् रामकालपाशम् तथैव च। वारुणम् पाशमस्त्रम् च ददाम्यहमनुत्तमम्। अशनी द्वे प्रयच्छामि शुष्कार्द्रे रघुनन्दन। ददामि चास्त्रम् पैनाकमस्त्रम् नारायणम् तथा। आग्नेयमस्त्रम् दयितम् शिखरम् नाम नामतः। वायव्यम् प्रथमम् नाम ददामि तव चानघ। अस्त्रम् हयशिरो नाम क्रौञ्चमस्त्रम् तथैव च। शक्तिद्वयम् च काकुत्स्थ ददामि तव राघव। कङ्कालम् मुसलम् घोरम् कापालमथ किङ्किणीम्। वधार्थम् रक्षसान्यानि ददाम्येतानि सर्वशः। वैद्याधरम् महास्त्रम् च नन्दनम् नाम नामतः। असिरत्नम् महाबाहो ददामि नृवरात्मजा। गान्धर्वमस्त्रम् दयितम् मोहनम् नाम नामतः। प्रस्वापनम् प्रशमनम् दद्मि सौम्यम् च राघव। वर्षणम् शोषणम् चैव सन्तापनविलापने। मादनम् चैव दुर्धर्षम् कन्दर्पदयितम् तथा। गान्धर्वमस्त्रम् दयितम् मानवम् नाम नामतः। पैशाचमस्त्रम् दयितम् मोहनम् नाम नामतः। प्रतीच्छ नरशार्दूल राजपुत्रमहायशः। तामसम् नरशार्दूल सौमनम् च महाबलम्। संवर्तम् चैव दुर्धर्षम् मौसलम् च नृपात्मजा। सत्यमस्त्रम् महाबाहो तथा मायामयम् परम्। सौरम् तेजः प्रभम् नाम परतेजोपकर्षणम्। सोमास्त्रम् शिशिरम् नाम त्वाष्ट्रमस्त्रम् सुदारुणम्। दारुणम् च भगस्यापि शीतेषु मानवम्। एतान् राम महाबाहो कामरूपान् महाबलान्। गृहाण परमोदारान् क्षिप्रमेव नृपात्मजा। स्थितस्तु प्राङ्मुखो भूत्वा शुचिर्मुनिवरस्तदा। ददौ रामाय सुप्रीतो मन्त्रग्राममनुत्तमम्। सर्वसङ्ग्रहणम् येषाम् दैवतैरपि दुर्लभम्। तान्यस्त्राणि तदा विप्रो राघवाय न्यवेदयत्। जपतस्तु मुनेस्तस्य विश्वामित्रस्य धीमतः। उपतस्थुर्महार्हाणि सर्वाण्यस्त्राणि राघवम्। ऊचुश्च मुदिता रामम् सर्वे प्राञ्जलयस्तदा। इमे च परमोदार किङ्करास्तव राघव। यद्यदिच्छसि भद्रम् ते तत्सर्वम् करवाम वै। ततो रामः प्रसन्नात्मा तैरित्युक्तो महाबलैः। प्रतिगृह्य च काकुत्स्थः समारभ्य च पाणिना। मानसा मे भविष्यध्वमिति तान्यभ्यचोदयत्। ततः प्रीतमना रामो विश्वामित्रम् महामुनिम्। अभिवाद्य महातेजा गमनायोपचक्रमे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 27 सर्गः।